तर्हि तत्र पठामि संस्कृतं नित्यम् इति श्लोकाः सन्ति किल, 4 श्लोकाः। अहं 4 श्लोकान् अपि जानामि इति भवतीषु काः का भवन्तः सर्वे जानन्ति। अस्तु, सम्यक्। तर्हि तत्र शिरीषा शीतल काः नाम तत्र किं भवतु, यदा वर्गे वयं वदामः शिरीषा महोदय, शिरीषा इति भवतु। अस्तु, किमर्थम् इत्युक्ते नामद्वयं भवति चेत् पुनः अस्माकं भ्रमः भवति। शीतल चेञ्ज् करोमि। हा, शिरीषा। अस्तु अस्तु, माधवी भगिनी प्रथम श्लोकं वदति वा? अस्तु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सरोजा भगिनी द्वितीयं श्लोकं वदति वा? तस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य कृते सदा भक्तो संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। शीर्षा भगिनी तृतीयं श्लोकं संस्कृतस्य कृते जीवन। संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। अहमेव चतुर्थं श्लोकं वदामि। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षण अनुकुर्याम विश्वं शान्तिसमन्वितम्। एवम् आदौ वयं ध्येयमन्त्रम् उक्त्वा एव अस्माकं वर्गस्य अथवा मेलनस्य अथवा अन्य कोऽपि कार्यक्रमः भवतु आरम्भं कुर्मः। तर्हि अत्र मुख्यतया ये शिक्षापरीक्षां लेखितुम् इच्छन्ति, अनन्तरं शिक्षा पुस्तके ये पाठ्यांशाः सन्ति तेषां पाठ्यांशानां परिशीलनार्थं तत्र पाठनम् इति भिन्नं, परिशीलनम् इति भिन्नं। पाठनम् इत्युक्ते प्रत्यंशं स्वीकुर्मः, उपस्थापनं भवति, अनन्तरम् अभ्यासः भवति इत्यादिकं। तत्र यथा अन्यत्र वयं प्राथमिकस्तरे द्वितीयस्तरे इत्यादिषु स्तरेषु पश्यामः किल, शिबिरेषु, तथा पाठनं। परन्तु अत्र तु तथा पाठनं न भवति। तद् अपेक्षया अत्र मुख्यतया परिशीलनम् इति भवति। परिशीलनं नाम वयं पूर्वं किञ्चित् ज्ञातवन्तः अथवा पठितवन्तः, तस्य परिशीलनं, तदनुगुणं वयम् अग्रे सरामः। कश्चित् अंशः वयं जानीमः सम्यक् रीत्या, तर्हि अस्तु जानीमः इति कृत्वा अग्रे गच्छामः, तत्र अधिकं समयं तत्र न दद्मः। अन्यः कश्चित् अंशः तत्र अस्माकं प्रश्नाः सन्ति अथवा सन्देहः वर्तते अथवा इतोपि अभ्यासः तत्र अपेक्षितः, तर्हि तत्र इतोपि किञ्चित् समयं यापयामः अभ्यासार्थं। तथा भवति। इदानीं तत्र भवन्तः उक्तवन्तः भवतां शिरीषा भगिन्याः समीपे पुस्तकं नास्ति। सरोजा भगिनी भवत्याः समीपे पुस्तकम् अस्ति वा? ज्योति गतवती, अत्र नास्ति। अस्तु, माधवी भगिनी? आं भगिनि, आं महोदय। अस्ति वा? अस्तु, तर्हि तत्र शिरीषायाः सर्वान् तस्य समीपे अपि पुस्तकानि सन्ति महोदय, पुरातन न भगिनि। एवं वा? अस्तु अस्तु अस्तु, अहं चिन्तयामि भवती अपि क्रीतवती। अस्ति, आसीत्, बट् इदानीम् अहं न कुत्र अस्ति इति न जानामि। अस्तु अस्तु, क्षम्यताम्। सम्यक्, चिन्ता नास्ति, आगच्छति पुस्तकं। तर्हि तत्र प्रथमः पाठः तत्र एवमस्ति। सरोजा भगिन्याः समीपे पुस्तकमस्ति, माधवी भगिन्याः समीपे पुस्तकमस्ति, ज्योत्याः समीपे अपि पुस्तकमस्ति, तत् पुस्तकम् अत्र अस्ति। मम पुस्तकम् आगच्छति, अहमपि क्रीतवान् गतसप्ताहे, मम पुस्तकम् आगच्छति। अस्तु, तर्हि तत्र
भारते तु करेस्पाण्डेन्स् कोर्स् इति वदन्ति, संस्कृत टु करेस्पाण्डेन्स् इति वदन्ति। अत्र वयं किञ्चित् नाम परिवर्तनं कृतवन्तः, डिस्टेन्स् लर्निङ्ग् प्रोग्राम् इति वदामः अमेरिका देशे। अस्तु, अत्र तु ओङ्कारः जयतु भारतं जयतु भारती इति अस्ति, संस्कृतभारती पत्रालयद्वारा संस्कृतम् इति अस्ति। अत्र किं भवति, संस्कृतविषयः अनुवादरूपेण किञ्चित् आङ्ग्लभाषया अपि भवति। वयम् आङ्ग्लभाषा यदस्ति तद् न पठामः, यदा पठामः संस्कृतेन पठामः। कथम्, उदाहरणम् अत्र अस्ति, वदामि कथमिति। तत्पूर्वं शिक्षा प्रथमः पाठः इति अस्ति, प्रथमः पाठः। तत्र काचित् सूक्तिः अस्ति। माधवी भगिनी, भवती सूक्तिं पठति वा? आं महोदय। सतां हि सन्देहपदेषु वस्तुषु प्रमाणमन्तः करणप्रवृत्तयः। अस्तु, सरोजा भगिनी भवती पठति वा? तामेव सूक्तिं पठतु। अस्तु महोदय। सतां हि सन्देहपदेषु वस्तुषु प्रमाणमन्तः करणप्रवृत्तयः। इदानीं तत्र पुस्तकमस्ति किल, एवं कुर्वन्तु, अत्र स्थापयन्तु, अस्तु वा? सो लेखनी अस्ति वा? पुस्तकमस्ति? लिखन्तु। अहं यत् वदामि तत् श्रुत्वा लिखन्तु, अन्यत्र मा पश्यन्तु। सतां हि सन्देहपदेषु, सतां हि सन्देहपदेषु वस्तुषु प्रमाणमन्तःकरणप्रवृत्तयः इति अस्ति, संधियुक्तं पदं। पदयुगलम् इत्येव वक्तव्यं। प्रमाणमन्तःकरण, प्रमाणमन्तःकरणप्रवृत्तयः, प्रवृत्तयः इति अस्ति। पुनः वदामि, सतां हि सन्देहपदेषु वस्तुषु लिखन्तु, प्रमाणमन्तःकरणप्रवृत्तयः। तत्र प्रमाणम् इति एकं पदम्, अन्तःकरणप्रवृत्तयः इति अन्यत् पदम्। सो तत्र एतद् उक्तं भवति, अस्तु वा? पुनः सतां हि सन्देहपदेषु वस्तुषु प्रमाणमन्तःकरणप्रवृत्तयः। इदानीं यत् भवन्तः लिखितवन्तः सन्ति तत्र एकक्षणम्, अत्र सेल्फ् एवाल्युयेशन् इति वदामः। कथं भवति इत्युक्ते अहम् अत्र लिखामि, भवन्तः तद् पश्यन्तु, दृष्ट्वा भवन्तः अपि प्रायः एकक्षणं दीयताम्। अस्तु, इदानीं भवन्तः द्रष्टुं शक्नुवन्ति इति चिन्तयामि। एकक्षणम्, अत्र एतत् करणीयम्, एतत् करणीयम्, एतत् करणीयम्, एतत् करणीयम्, अनन्तरम् एतत् करणीयम्। अस्तु, द्रष्टुं शक्नुवन्ति वा भवन्तः? आम् महोदय। अस्तु, सतां हि सन्देहपदेषु वस्तुषु प्रमाणमन्तःकरणप्रवृत्तयः इति अस्ति। सो अत्र भवन्तः यत् लिखितवन्तः किल, सेल्फ् एवाल्युयेशन् कुर्वन्तु। यत्र यत्र दोषः वर्तते तत्र तत्र -0.1 अङ्कः। सतां हि सन्देहपदेषु वस्तुषु प्रमाणमन्तःकरणप्रवृत्तयः।
सेल्फ एवल्यूशन अभवत् वा? आम् सर्वाः कृतवत्यः? आम् आम् महोदय महोदय। तो तर्हि -4 का शून्यम् अङ्कं प्राप्तवती? इत्युक्ते सर्वं शुद्धं शून्यमेव महोदय शून्यं। हा ज्योति भवत्याः -4 -4 तो तत्र इदानीं पदच्छेदं कुर्मः। प्रथमं पदं किं? सताम् इति एकं प्रथमं पदं। हि इति द्वितीयं पदं। सन्देहपदेषु इति तत्र एकं पदं पदद्वयम्? एकं पदं सन्देहपदेषु एकं पदम् समस्तपदं महोदय समस्तपदम् एकं पदं वा? सन्देहः इति अस्ति, सम् इति अस्ति, उपसर्गः देहः इति अस्ति। तत्र तु समस्तपदं सन्देहः समस्तपदम् एकमेव पदं। सन्देहपदेषु एकमेव पदं। सप्तमी बहुवचनं। तत्र स्पेस् भवति चेत् तत्र अशुद्धं। सन्देहपदेषु वस्तुषु इति अनन्तरं पदम्। अनन्तरं प्रमाणम् इति एकं पदम्। अनन्तरम् अन्तःकरणप्रवृत्तयः इति अस्ति। अन्तःकरणप्रवृत्तयः इति समस्तपदं तत्र। तत्रापि अन्तःकरणम् इति तदपि समस्तपदं तत्र। अनन्तरं तत्र प्रवृत्तिः इति अस्ति। सो अन्तःकरणं प्रवृत्तिः, अन्तःकरणप्रवृत्तिः, अन्तःकरणप्रवृत्तयः इति भवति। अस्तु वा? तो तर्हि एकैकं पदं स्वीकुर्मः। तत्र किञ्चित् विश्लेषणं कुर्मः शीघ्रं। सताम् इति अस्ति। सतां तत्र सताम् इति यदा प्रथमं तु नामपदं वा क्रियापदं वा? नामपदं। सताम् इति नामपदं। नामपदं भवति चेत् तत्र मुख्यतया पञ्च अंशान् वयं वदामः। कथम्? उदाहरणं रामाणाम् इति पदं। तत्र किं वदामः? प्रथमं तु अकारान्तः इति वदामः। अकारान्तः पुल्लिङ्गः। सो अन्तं किं? लिङ्गं किम्? अनन्तरं शब्दः का? अकारान्तः पुल्लिङ्गः रामशब्दः। तत्र अंशत्रयम् अभवत्। अनन्तरं षष्ठी विभक्तिः बहुवचनं तथा नामपदं भवति चेत् पञ्च अंशान् वयं वदामः। उदाहरणं गोविन्दः। गोविन्दः इत्युक्ते कश्चित् पुरुषः कैलिफोर्निया मध्ये वसति, ट्रेसी इति नगरं तथा वदामः किल? तथा पदानामपि एवं तत्र पदपरिचयः इति वदामः। तन्निमित्तं पञ्च अंशान् वयं वदामः। रामाणाम् इति पदं तत्र अकारान्तः पुल्लिङ्गः रामशब्दः षष्ठी विभक्तिः बहुवचनं। तथा सताम् इति वदन्तु। तत्र किम् अन्तं, कः शब्दः, किं लिङ्गं, का विभक्तिः, किं वचनं? प्रथमं तु अन्त। अन्तविषये किम् अन्तं स्यात्? हिण्ट् ददामि। भवताम् इति हिण्ट्। सो प्रथम एकवचनं? न प्रथमं तु अन्तविषये। भवताम् इति पदं भवतां देशः भारतम् इति वदामः। भवताम् भवत् शब्दः खलु महोदय? तकारान्तः वा? तकारान्त। मरुताम् इति यदि अहम् उक्तवान् तदा ज्योति उक्तवती स्यात्। अस्तु। तत्र भवतां तथा सतां तकारान्त। तथैव किं लिङ्गं? तत्तु स्त्रीलिङ्गं वा? सतां पुल्लिङ्गं नपुंसकलिङ्गं पुल्लिङ्गं पुल्लिङ्गमेव भवतामिति हिण्ट् दत्तवान्। भवतामिति पर्पस् तद् भवतामिति उक्तवान्। तकारान्तः पुल्लिङ्गः भवत् शब्दः
षष्ठी विभक्तिः बहुवचनं तथैव तकारान्तः पुल्लिङ्गः सत् शब्दः षष्ठी विभक्तिः बहुवचनं। सत् सत् इत्युक्ते किं? सत् सन्तौ सन्तः तथा बहुवचनं वा महोदय? सन् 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 सन्तौ सन्तः इति तत्र भवति। सो तत्र क्षम्यतां तत्र मयापि एतत् वक्तव्यं। प्रथमाविभक्ति एकवचने किं भवति इति। प्रायः सन् इति न भवति। सन् इति तत्र शत्रन्ते भवति अस् धातोः। अत्र प्रायः किञ्चित् भिन्नं स्यात्। सत् इत्येव स्यात्। अहं किञ्चित् परिशील्य वदामि। भवतु तत्र तकारान्तः इति तत् शुद्धं। तकारान्तः पुल्लिङ्गः सत् शब्दः षष्ठी विभक्तिः एकवचनं क्षम्यतां बहुवचनं सताम् इत्युक्ते साधुजनः इति अर्थः। सन्तः साधुजनः यः तादृशः जनः सतां हि इत्युक्ते उत्तमजनः इति सात्विकः इति अर्थः। तादृशजनः इति सतां हि इति कदाचित् ध्रुवीकरणं भवति। इत्युक्ते उत्तमः इति रूपेण उत्तमः सात्विकः तादृश तद् अर्थः। सतां हि तत्र सन्देहपदेषु सन्देहपदेषु इत्युक्ते सन्देहः इति वयं जानीमः। अस्माकं भाषासु अपि सन्देहः इति अस्ति। इत्युक्ते यत्र स्पष्टता नास्ति, यत्र स्पष्टता नास्ति तत्र सन्देहः अस्ति इति वदामि। सन्देहः तत्र सन्देहपदेषु इत्युक्ते सन्देहपदं नाम तत्र वयं वदामः किल तत्र आङ्ग्लभाषया वाट् स्टेप् शुड् ऐ टेक् तदेव अत्र। इत्युक्ते अत्र गच्छामि वा अत्र गच्छामि वा तादृश एतद् भवति किल सन्देहपदम् इति वदामः। सन्देहपदेषु वस्तुषु तो कदाचित् उदाहरणं प्रभाते उत्थाय केवलं जोक् रूपेण वदामि चायं पिबामि वा काफी पिबामि वा इति तत्र तथा सामान्यः सन्देहः स्यात् अथवा तत्र अन्य विषयाः भवन्ति। यथा अर्जुनस्य विषये अर्जुनस्य पुरतः युद्धसमये आगतः किल युद्धं करोमि वा न करोमि वा इति तथा। सन्देहपदेषु वस्तुषु वस्तु इत्युक्ते तत्र वस्तु इति यत् पदमस्ति प्रथमं तु वस्तु इति वस्तुषु वदन्तु तस्य एतद् प्रवरं वदन्तु पदस्य अकारान्तमेव प्रथमं किं वक्तव्यं नामपदम् इति वक्तव्यं। प्रथमं तु तत् बैफर्केशन् करणीयं नामपदं क्रियापदं। नामपदं भवति चेत् पञ्च विषयाः। अकारान्त अत्र नपुंसकलिङ्ग सप्तमी बहुवचनम्। अस्तु किम् अन्तम्? अकारान्त वस्तुषु उकारान्तः नपुंसकलिङ्गः वस्तुशब्दः वस्तु वस्तुनि वस्तूनि इति भवति। अस्तु वा? तत्र प्रथमाविभक्तौ तत्र वस्तुषु इति सप्तमी विभक्तिः बहुवचनं सत्यं। वस्तु इति यदस्ति तद् वस्तु सामान्यतया वयं वस्तु इत्युक्ते किं चिन्तयामः? फिजिकल् किमपि वस्तु इति चिन्तयामः। दूरवाणी उपनेत्रं तथा न। वस्तु इत्युक्ते फिजिकल् एव भवतु इति नास्ति, विचारः अपि भवितुम् अर्हति। तत्र अस्मिन् तत् विचाराः इत्यपि भवति, विषयाः इत्यपि भवति। सन्देहपदेषु वस्तुषु यत्र भवतु यत्किमपि भवतु तत्र सतां हि सन्देहपदेषु वस्तुषु प्रमाणं किं? तेषां प्रमाणं किं? सो यदा उदाहरणं कश्चित् सज्जनः साधुपुरुषः सः तस्य मनसि आगच्छति एतत्
उत्तममार्गः कः, अनुत्तममार्गः कः? सामान्यतया अस्माकमपि भवति। तत्र सः किं चिन्तयेत्, सः किं प्रमाणम् इति सः तत्र स्वीकरोति, सः स्वीकरोति तस्य अन्तःकरणप्रवृत्तिः यः भवति तदेव सः प्रमाणमिति चिन्तयति। अन्तःकरणप्रवृत्तिः, अन्तःकरणप्रवृत्तयः तत्र कः वदति, का वदति? तत्र पञ्च विषयान् वदतु। नामपदं वा क्रियापदं वा? अन्तःकरणप्रवृत्तयः नामपदमेव। सरोजा भवती वदतु। नामपदं नामपदम् इकारान्त स्त्रीलिंग प्रवृत्ति इकारान्तः स्त्रीलिङ्गः अन्तःकरणप्रवृत्ति सर्वं वक्तव्यम्। अन्तःकरणप्रवृत्तिशब्दः प्रवृत्तिशब्दः प्रथमा बहुवचनं। प्रथमा विभक्तिः बहुवचनं। प्रथमा विभक्तिः बहुवचनं। भगिनी अत्र मतिवत् खलु, अत्र मतिवत् इकारान्त इकारान्त। ओके ओके इकारान्त। भवती किम् उक्तवती? मम चिन्तनमस्ति नदीवत्। ओ न न न, अहं न श्रुतवान्, तर्हि मम दोषः। सो इकारान्तः, ह्रस्व इकारान्त। अहम् उक्तवती ईकारान्त। न इकारान्त। इकारान्तः स्त्रीलिङ्गः अन्तःकरणप्रवृत्तिशब्दः प्रथमा विभक्तिः बहुवचनम्। अस्तु वा? तथा पञ्च विषयाः। यदा कदापि भवन्तः अन्यानपि यदा पाठयन्ति, प्रौढान् बालान् इत्यादीन्, यत्र एतत् वक्तव्यं तत्र, न तु प्राथमिकस्तरे एतत् न वक्तव्यम्। इत्युक्ते शब्दानां विषये जानन्ति इत्यादिकं, तत्र एवमेव नामपदं भवति चेत् पञ्चविषयाः: अन्तं, लिङ्गं, शब्दः, विभक्तिः, वचनम्। एवं पञ्चविषयान् वयं वदामः। इकारान्तः स्त्रीलिङ्गः अन्तःकरणप्रवृत्तिशब्दः प्रथमा विभक्तिः बहुवचनं, तथा वदामः। अस्तु वा? सो सतां हि सन्देहपदेषु वस्तुषु प्रमाणं, तेषां प्रमाणं किं? तेषां प्रमाणं भवति अन्तःकरण, तेषामेव अन्तःकरणप्रवृत्तिः अस्ति किल, तदेव। इत्युक्ते ते तु सात्विकजनाः, साधुजनाः। ते जानन्ति किम् उत्तमं, किम् अनुत्तमं, किं साधु, किम् असाधु इति। तदनुगुणं ते तत्र निर्णयं स्वीकुर्वन्ति इति। अन्ये वयं किं कुर्मः? प्रमाणं किं भवति? प्रमाणम् इत्युक्ते प्रमाणम् इत्युक्ते अर्थं जानामि, विभक्ति नपुंसकलिङ्ग। अकारान्तः नपुंसकलिङ्गः प्रमाणशब्दः प्रथमा विभक्तिः एकवचनं। साधुजनः जानाति वा तु अन्तःकरण तस्य प्रमाणं भवति वा? अन्तःकरणप्रवृत्तिः इत्युक्ते किम्? अन्तःकरणं नाम किम्? अस्माकं मनः, बुद्धिः तदनुगुणं किल। तद् कथम् अस्माकं संस्कारः, कथम् अस्माकम् एतदस्ति इत्यादिकं। सात्विकजनः भवति चेत् तस्य बुद्धिः तथैव भवति। सः तस्य यत्किमपि उदाहरणं तत्र एतत् करोमि, एवं करोमि वा अथवा एवं करोमि वा, यदा सः तत्र सन्देहः भवति, सदा तु तस्य पूर्वतन तत्र संस्कारः इत्यादिकं तदनु फलं स्वयं चिन्तयति किं करोमि इति। इत्युक्ते स्वयमेव सः प्रमाणम् इव स्वीकरोति सः। अन्यम् इत्युक्ते वयं कदाचित् किं कुर्मः, अपरं पृच्छामः किल, अथवा अपरः टेस्ला क्रीतवान्, वयमपि टेस्ला क्रीणीमः इति चिन्तयामः। तथा
तथा न भवति। यद् आवश्यकं तदनुगुणं तद् भवति अन्तःकरणप्रवृत्तिः इति। इत्युक्ते अन्यथा अपि वयम् एकं गीतं श्रुतवन्तः किल, क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे इति। सो अन्तःसत्त्वं यदस्ति तदनुगुणमेव ते क्रियायां सिद्धिं प्राप्नुवन्ति। अवगतम्? अस्तु। सो अत्र किञ्चित् एतादृश एकवचनं प्रथम एकवचनं वा महोदय? द्वितीयविभक्तिरूपं स्वीकरोति वा? अत्र वयम् अन्तःकरणप्रवृत्तयः सतां हि सन्देहपदेषु वस्तुषु अत्र प्रमाणं कीदृश? अत्र द्वितीयविभक्तिरूपं वा? सो एवं प्रश्नः भवति अस्माकं, सन्देहपदम् आगच्छति अस्माकं। किं करणीयम्? अत्र प्रथमविभक्ति वा द्वितीयविभक्ति वा? तदर्थमेव अत्र किं करणीयमस्ति? प्रथमं यदा एतत् निमित्तं प्रथमं क्रियापदं किम् इति चिन्तनीयं। प्रथमं विभक्तिविषये न चिन्तनीयम्। अत्र क्रियापदं किम्? अत्र सताम् इति अस्ति। क्रियापदं वा सताम् इति? नामपदमेव। हि इति अस्ति। क्रियापदं वा? अव्ययम्। नामपदम् अव्ययम्। अस्तु वा? सन्देहपदेषु क्रियापदं वा? नास्ति। वस्तुषु क्रियापदं वा? प्रमाणं क्रियापदं वा? नास्ति। प्रमाणमिति कृदन्तरूपं, धातुः अस्ति परन्तु कृदन्तरूपं तत्। अन्तःकरणप्रवृत्तयः, तत्र करण कृ इति धातुः अस्ति, प्रवृत्तिः वृत् इति धातुः अस्ति, परन्तु अन्ततो गत्वा नामपदं तदपि। क्रियापदं किम्? अस्ति अथवा भवति इति। भवति किं भवति? प्रमाणं भवति। प्रमाणं भवति इति यदा भवति, प्रमाणम् इति का विभक्तिः? प्रथमा विभक्ति। अवगतम्? प्रमाणं भवति। तत्र प्रमाणम् इति अस्ति। प्रमाणं कुत्र भवति? तत्र प्रमाणमिति किं प्रमाणं भवति इति पुनः प्रश्नः आगच्छति। किं प्रमाणं भवति इति? महोदय, प्रश्नः अस्ति, प्रमाणं प्रथमा विभक्ति वा द्वितीया विभक्ति मन्ये? किं भवति? प्रमाणं भवति इति। अस्तु वा? किम् इति? प्रमाणः खलु? प्रमाणः खलु रूपं प्रथमा विभक्ति? प्रमाणम् इति। प्रमाणं नपुंसकलिङ्गं। कन्नडा तेलुगु भाषायां किञ्चित् भिन्नं, परन्तु संस्कृतेन नपुंसकलिङ्गपदं। किं भवति? प्रमाणं भवति। पुनः किं प्रमाणं भवति? अन्तःकरण, तत्र का इति अपि भवितुम् अर्हति, परन्तु किम् एव वयं यथा वयं पूर्वं उक्तवन्तः, प्राथमिकस्तरे पठितवन्तः किल, पुरुषः भवति तत्र तु कः, महिला भवति का, अन्यत्र सर्वत्र किम् इति वदामः। तत्र वस्तु भवतु किमपि भवतु, अत्र पुनः किं प्रमाणं भवति? अन्तःकरणप्रवृत्तयः प्रमाणं भवति। अन्तःकरणप्रवृत्तयः कुत्र प्रमाणं भवन्ति? तत्र तु भवन्ति इति वक्तव्यम् इदानीं। अन्तःकरणप्रवृत्तयः। महोदय, एकः प्रश्नः। सो किं भवति प्रमाणं? चिन्ता नास्ति। तत्र तु अड्जेक्टिव् रूपेण भवन्ति। अड्जेक्टिव् नास्ति तत्र, क्षम्यतां, विशेषणं नास्ति। उदाहरणं कथं? मम पुत्रः वैद्यः भवति, तथा। अवगतम्? भवति, कः भवति? मम पुत्रः भवति। मम पुत्रः कः भवति? मम पुत्रः वैद्यः भवति, तथा। तदर्थमेव अत्र ईकारान्त स्त्रीलिंग बहुवचने अस्ति अन्तःकरणप्रवृत्तयः, परन्तु अत्र प्रमाणम् एकवचने। सत्यं, तत्र विशेषभावः नास्ति किमपि अत्र। अस्तु। किमपि एकं वस्तु अन्यत् वस्तु भवति इति अर्थः। तत्र तावदेव वस्तुद्वयम् अस्ति अत्र।
अन्तःकरणप्रवृत्तिः इति एकं वस्तु, प्रमाणमिति अन्यत् वस्तु, अथवा एकः विषयः अन्यविषयः, तथापि स्वीकर्तुं शक्नुमः वा? भवति, किं भवति? प्रमाणं भवति। सो माधवी भगिन्याः प्रश्नः यः अस्ति, अत्र का विभक्तिः इति कथं चिन्तनीयं? तदर्थमेव प्रथमं भवन्तः किं कुर्वन्तु, यत्र कुत्रापि क्रियापदं गृह्णन्तु, क्रियापदं स्वीकृत्य ततः विश्लेषणं कुर्वन्ति चेत् तदा अवगच्छन्ति किं पदं प्रथमा विभक्तौ अस्ति, किं पदं द्वितीया विभक्तौ अस्ति। अत्र तु प्रमाणमिति प्रथमा विभक्तौ भवति। भवति इति क्रियापदं, किं भवति? प्रमाणं भवति। किं प्रमाणं भवति? अन्तःकरणप्रवृत्तयः प्रमाणं भवन्ति इति वक्तव्यं। किमर्थं प्रवृत्तयः इति बहुवचने अस्ति। पुनः केषु केषाम् अन्तःकरणप्रवृत्तयः प्रमाणं भवन्ति? सताम् अन्तःकरणप्रवृत्तयः प्रमाणं भवन्ति। सताम् अन्तःकरणप्रवृत्तयः कुत्र प्रमाणं भवन्ति? सताम् अन्तःकरणप्रवृत्तयः वस्तुषु प्रमाणं भवन्ति। पुनः कीदृशेषु वस्तुषु? संदेहपदेषु वस्तुषु। तेन एवं सताम् अन्तःकरणप्रवृत्तयः अथवा अन्तःकरणप्रवृत्तयः सताम् अथवा संदेहपदेषु वस्तुषु सताम् अन्तःकरणप्रवृत्तयः प्रमाणं भवति हि इति तत्र योजयामः। अस्तु वा? अवगतम्? अधिकं विश्लेषणं न आवश्यकं, परन्तु मुख्यतया एवं पदविश्लेषणं कर्तुम् अभ्यासः भवति, तर्हि शिक्षा परीक्षां सुलभतया भवन्तः लेखितुं शक्नुवन्ति। तद् मुख्यम्। अस्तु, अग्रे सरामः। एकः प्रश्नः, सन्देहपदेषु वस्तुषु। सो वस्तुषु विशेषण भवति खलु, कीदृशेषु वस्तुषु संदेहपदेषु वस्तुषु। सत्यं सत्यं, तत्र तु विशेषणविशेषभावः अस्ति। संदेहपदेषु इति विशेषणं, वस्तुषु इति विशेष्यं। तदर्थमेव द्वयमपि तत्र नपुंसकलिङ्गे अस्ति, पदद्वयमपि सप्तमी विभक्तौ बहुवचने। अस्तु वा? अग्रे सरामः। इदानीं तदनन्तरम् आङ्ग्लभाषा किञ्चित्। विजया भगिनी स्वागतम्। नमस्ते महोदय, अहं विलम्बेन आगतवती। चिन्ता, पुस्तकमस्ति वा? पुस्तकमस्ति, गृहे अस्ति, इदानीं समये मम समीपे नास्ति। अस्तु अस्तु, अग्रिमसमये भवति तदपि आनयतु। अस्तु, वयम् इदानीं प्रथमपाठं परिशीलयन्तः। नूतनं पुस्तकं शिक्षा मम समीपे 2014 वा। जानामि, भवन्तः सर्वे 2010 मॉडल सन्ति भवन्तः। मॉडल being used in a fun way, PUN। परन्तु कोऽपि भिन्नमस्ति वा? 2010 मॉडल सन्ति। परिवर्तनमस्ति वा? नूतन किञ्चित् परिवर्तनं स्यात्। अहं तत्र लिंक् प्रेषयामि, क्रीणातु। अस्तु वा? अहमपि कृतवान्। मम एतत् पुस्तकं मम पत्न्याः अत्र अस्ति, सापि पठति अत्र। ज्योति भगिनी, अहं कृतवान् मम पुस्तकं गतसप्ताहे। अत्र शिरीषा भगिनी अपि कृतवती अस्ति, माधवी भगिनी प्रायः क्रीणीयात्। सो किमर्थमित्युक्ते एवं पुस्तकं भवति चेत् समानपुस्तकं भवति किल, तेन तत्र भ्रमः इत्यादिकं न भवति। तदर्थमेव प्रायः तत्र परिवर्तनं तु अस्ति। 2010 तत्पूर्वमपि परिवर्तनं कृतमासीत्, परन्तु यदा एकमेव पुस्तकमिति कृतवन्तः किञ्चित् परिवर्तनं कृतवन्तः सन्ति। अस्तु, तत्र आङ्ग्लभाषा किञ्चित् अस्ति। तदनन्तरम् इदानीं माधवी भगिन्याः समीपे, सरोजा भगिन्याः समीपे पुस्तकमस्ति, मम समीपे अस्ति। अहं पठामि। कथं पठामि इति पश्यन्तु। प्रियमित्र, अत्र तु किमस्ति? डियर् फ्रेंड इति अस्ति। डियर् फ्रेंड इति न वदामि, अहं किं पठामि? प्रियमित्र, नमस्कारः। तत्र तु किमस्ति? नमस्कारास्तु टु यू इति अस्ति। नमस्कारः अथवा नमस्ते। अत्र किमस्ति? तत्र
दूरस्थशिक्षणमाध्यमेन संस्कृतं पठितुम् इच्छति इति महान् सन्तोषः। अथवा अत्र तु अभिनन्दनम् इति अस्ति, बेस्ट् विशस् इति अस्ति। किमपि किञ्चित् वदामः। मम उद्देशः कः? यदा आङ्ग्लभाषा भवति तदा भवन्तः आङ्ग्लभाषया मा पठन्तु। यद्यपि आङ्ग्लभाषा अस्ति, भवन्तः संस्कृतेन पठन्तु, अस्तु वा? तदा भवन्तः सुलभतया परीक्षां लेखितुं शक्नुवन्ति, अस्तु वा? तथा अस्ति। तो तत्र वदति अत्र आङ्ग्लभाषा यदस्ति, इदानीम् आङ्ग्लभाषा एव पठामः। किमर्थम् इत्युक्ते कदाचित् वयं गृहे किं कुर्मः, सामान्यतया स्वभाषया वदामः, परन्तु यदा किमपि एमर्जेन्सी भवति तदा आङ्ग्लभाषया बालान् वदामः। उदाहरणं रोड् क्रासिङ्ग् समये अथवा चुल्यां तत्र अग्निः अस्ति, मा स्पर्शतु इति यदा वदामः, डोण्ट् टच् इति। सो तथा यत्तत् बालः शीघ्रम् अवगच्छतु इति भवति, तदा तदा आङ्ग्लभाषया वदामः। अथवा यया भाषया सः शीघ्रम् अवगच्छेत् तया भाषया वदामः। तथा भवन्तः अपि इदानीं माधवी भगिनी तत्र अस्ति किल, तदनन्तरं वदतु तृतीयं वाक्यं। We presume अस्ति वा तत्र? आम् महोदय। तत् पठतु। किमर्थम् आङ्ग्लभाषा भवती पठति चेत् अन्ये सर्वे प्रायः अवगच्छेयुः। पठतु। We presume that you have set aside a few precious hours of your day for the study of Sanskritam. अवगतवन्तः? सो किञ्चित् समयः तत्र यापनीयः अभ्यासार्थं प्रतिदिनं। तद् न भवति तद् परीक्षां लेखितुं न शक्नुवन्ति, अस्तु वा? अनन्तरं तत्र प्रथम पाठः अत्र अस्ति इति ते वदन्ति। अत्र तु थर्ड् सेमेस्टर् इत्युक्ते भारते तु 1 in 6 months तत्र तत्तत् स्तरीयं पठित्वा परीक्षां लेखितुं शक्नुवन्ति इति मत्वा तथा लिखितवन्तः। सो पूर्वतन पूर्वतन अंशाः के इति। प्रथम अंशः भवति विशेषणविशेष्यभावः इति अस्ति। सो विशेषणविशेष्यभावः इदानीमेव किञ्चित् वयं पठितवन्तः। तत्र विशेषणविशेषभावः इत्युक्ते पदद्वयं भवति। एकं पदं विशेष्यमिति वदामः, द्वितीयं पदं विशेषणम् इति वदामः। उदाहरणम् उत्तमः बालकः इति अस्ति। सो बालकः इति पुल्लिङ्गे अस्ति, तदर्थमेव उत्तमः इति विशेषणं, तत्पदं पुल्लिङ्गे भवति। बालकः इति प्रथमा विभक्तौ अस्ति, तदर्थमेव उत्तमः अपि प्रथमा विभक्तौ भवति। बालकः इति एकवचने अस्ति, तदर्थमेव उत्तमः अपि एकवचने भवति। तथा विशेषणविशेष्यभावः इत्युक्ते यथा विशेष्यं तथा विशेषणं। तन्नाम यद् लिङ्गं विशेषस्य तदेव लिङ्गं विशेषणस्य। या विभक्तिः विशेषस्य सा एव विभक्तिः विशेषणस्य। यद् वचनं विशेषस्य तदेव वचनं विशेषणस्य। इदानीं कृपया लिखन्तु तद् यत् अहम् उक्तवान्, अस्तु वा? सो मीन् भवन्तः तत्तु महिला एव सन्ति, तदर्थं भवत्यः इत्येव वक्तव्यं मया। भवत्यः यत् तत्र लिखन्तु, सारांशः अपि भवितुम् अर्हति। विशेषणं विशेष्यं, लिङ्गे विभक्त्यां वचने च समानरूपं तत्र भवन्ति, समानरूपं भवति तथा किमपि। अथवा यद् लिङ्गं विशेषस्य तदेव लिङ्गं विशेषणस्य या विभक्तिः तथापि लिखितुं शक्नुवन्ति। लिखन्तु। योजया। सो तत्र इदानीं किं कुर्मः, शीघ्रं यत्र वयं स्मः किल तत्र किमपि वस्तु स्वीकुर्मः। तत्र वस्तु नाम भवतु
अनन्तरं तत्र किञ्चित् विशेषणं योजयामः। उदाहरणं पुस्तकम् इति वस्तु। एतद् उत्तमं पुस्तकं तथा वदामः। अस्तु वा? किमपि वस्तु भवतु, चिन्ता नास्ति। वाक्यमपि न आवश्यकं, केवलं वस्तु, तेन सह तत् पदं, वस्तुसूचकं पदं, तेन सह तद् विशेषणसूचकम् अन्यत् पदं योजयामः। अस्तु वा? उत्तमं, सुन्दरं, तीक्ष्णी अथवा अङ्कनी। वर्ण, कोऽपि वर्णः श्वेतं तथापि वक्तुं शक्नुमः। तीक्ष्णी अङ्कनी। तीक्ष्णा, तीक्ष्णा अङ्कनी। अङ्कनी, अङ्कनी तीक्ष्णा नास्ति, तत्र तस्य अङ्कन्यां यदस्ति तद् किं वदामः, अहमपि न स्मरामि। लेखनी भवति चेत् मषि इति वदामः, अत्र तु प्रायः अन्यत् पदं स्यात्। अस्तु, तद् तीक्ष्णा अस्ति। अथवा लेखन्याः किं वदामः, कृष्णा लेखनी। अङ्कन्याः अग्रं तीक्ष्णम्, अग्रभागः, अग्रभागः तीक्ष्णः इति। भागः इति पुल्लिङ्गं। तीक्ष्णः अग्रभागः। तीक्ष्णः अग्रभागः। कृष्णा लेखनी। कृष्णा लेखनी। कृष्णा लेखनी। अस्तु, तत्र कृष्णवर्णीया लेखनी इति वक्तव्यं, चिन्ता नास्ति। पातलः स्यूतः। पातलः स्यूतः। कृष्णा लेखनी चिन्ता नास्ति, कृष्णवर्णीया अपि चिन्ता नास्ति। विजया भगिनी। नीला शाटिका। नीला शाटिका। ज्योति। न उक्तवती। नीला रूलर किम् इति न जानामि। मापिका। नीला मापिका। नीला मापिका। अस्तु, उत्तमं। तथा तत्र तु यथा वयं पूर्वं पठितवन्तः, ज्ञातवन्तः, तत्र लिङ्गं समानं स्यात्, विभक्तिः समाना स्यात्। विभक्तिः इति स्त्रीलिङ्गे, विभक्तिः समाना स्यात्। पुनः तत्रापि विशेषणविशेष्यभावः। वचनम् इति नपुंसकलिङ्गे, वचनम् अपि समानं स्यात्। लिङ्गं समानं स्यात्, विभक्तिः समाना स्यात्, वचनं समानं स्यात्। अस्तु वा? तथा तो भवन्तः अस्मिन् सप्ताहे किं कुर्वन्तु, भिन्नानि पदानि, भिन्ना लिङ्गं भिन्नं भवेत्, विभक्तिः भिन्ना भवेत्, वचनं भिन्नं भवेत्, तथा चिन्तयन्तु। चिन्तयित्वा तत्र यथायोग्यं विशेषणानि योजयन्तु, अभ्यासं कुर्वन्तु। अस्तु वा? सः प्रथम अभ्यासः, विशेष्यभावस्य अभ्यासः। अस्तु, अनन्तरं तत्र प्रयोगः इति द्वितीयः अंशः। तत्र प्रयोगः इति, सो संस्कृतव्याकरणे प्रयोगः इति काचित् संज्ञा तत्र अस्ति। प्रयोगः इत्युक्ते किं जानन्ति वा? कर्तरिप्रयोगः वा? कर्तरिप्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः इति वदामः। प्रयोगत्रयम् अस्ति। प्रयोगः इत्युक्ते तत्र वयं वाक्यानि वदामः। तत्र यदा वाक्यानि वदामः तत्र क्रियापदं कीदृशं भवति इति तत्र तदनुगुणं प्रयोगः इति भवति। इत्युक्ते एकरीत्या इदानीं वयं जानीमः, तत्र संस्कृतव्याकरणे प्रथमं तु मुख्यतया एकरीत्या चिन्तयामश्चेत् अक्षराणि वयं जानीमः। अ आ इ ई तथा स्वराः, क ख ग घ इत्यादीनि व्यञ्जनानि, तत् सर्वं तत्र अक्षराणि इति वदामः। अक्षरमाला, वर्णमाला, अक्षरमिति वदामः। सो अक्षरस्तरे तत्र
सन्धिः इति भवति। सन्धिः इत्युक्ते अक्षरद्वयं भवति, तयोः मध्ये किमपि भवति, तेन सन्धिः इति भवति। इदानीं वयं पठितवन्तः तत्र किं पठितवन्तः तत्र प्रमाणमन्तःकरणप्रवृत्तयः इति अस्ति। प्रमाणम् इति अन्ते तत्र अनुस्वारः भवति। अन्तःकरणप्रवृत्तयः तत्र आरम्भे अ इति अस्ति। तेन किम् अभवत्, अनुस्वारस्य स्थाने मकारः तत्र आगतः, तत्र सन्धिः इति वदामः। तथा वयं सन्धिविषये जानीमः एव। अक्षरस्तरे सन्धिः इति भवति। अनन्तरम् अक्षरम् अनन्तरं भवति पदम् इति भवति। भारते बेङ्गळूरुनगरे अक्षरमिति कार्यालयः, अमेरिकादेशे आल्डी वर्जीनिया तत्र पदम् इति अस्माकं कार्यालयस्य नाम। भारते अक्षरम्, अमेरिकादेशे पदं भवतु नाम। अक्षरस्तरे सन्धिः, पदमिति भवति। पदस्तरे तत्र समासः इति भवति। इदानीमेव वयं उक्तवन्तः अन्तःकरणमिति अस्ति, प्रवृत्तिः इति अस्ति। पदद्वयं वयं योजयामः, तेन अन्तःकरणप्रवृत्तिः इति समस्तपदं भवति, समासः इति वदामः। अक्षरस्तरे सन्धिः, पदस्तरे समासः। अनन्तरं वाक्यमिति भवति। वाक्यस्तरे कारकम् इति वदामः। किं वदामः? कारकम् इति वदामः। कारकम् इत्युक्ते किं? कारकम् इत्युक्ते इदानीं वाक्यम् इत्युक्ते किं? पदानां समूहः भवति किल? अर्थवत् यदा वयं पदानि योजयामः तदेव वाक्यं भवति। सो वाक्यपदानि भवन्ति। वाक्ये अनेकानि पदानि भवन्ति, परन्तु एकमेव पदं मुख्यं भवति। यथा वाक्यं वनम् इति चिन्तयामः। वनम् इति जानन्ति किल? वनम्, अरण्यं। वने कः राजा? वने कः राजा? सिंहः राजा भवति। तथा वाक्यम् इति वने क्रियापदमेव राजा। वाक्यमिति वने क्रियापदमेव राजा। इत्युक्ते क्रियापदं विना वाक्यमेव न भवति। यत्किमपि भवतु वाक्यं। सो उदाहरणं पुनरेकवारं वदतु महोदय, अहं न अवगच्छामि। सो भवती वनं जानाति वा? वने कः राजा जानाति वा? सिंहः। तथा भवती वाक्यमिति अस्ति किल, पदानां वनम् इति चिन्तयतु। वाक्यम् अस्ति किल, वाक्यम्। उदाहरणं रामः प्रभाते उत्थाय कार्यालयं गच्छति इति वाक्यं। तत्र रामः प्रभाते उत्थाय कार्यालयं गच्छति इति भिन्नानि पदानि सन्ति। तदेव चिन्तयतु, वाक्यं वनम् इति। तत्र यथा वने राजा भवति, यदि वाक्यमपि वनं भवति, तत्र कः राजा? क्रियापदमेव राजा। वाक्यमस्ति किल, वाक्ये क्रियापदमेव राजा भवति। अन्यानि पदानि राजा न भवन्ति। अन्यानि पदानि प्रजाः भवन्ति। केवलं क्रियापदमेव राजा भवति। अवगतम्? आं महोदय। राजा इत्युक्ते मुख्यत्वम् इति अर्थः। इत्युक्ते तदेव मुख्यम् इति अर्थः, अन्यत् किमपि नास्ति। सो कारकम् इत्युक्ते क्रियापदं भवति किल, सो क्रियापदं भवति। क्रिया उदाहरणं राजा भवति, अन्ये जनाः तत्र भवन्ति किल। उदाहरणम् अत्र एतद् आधुनिकं तत्र यद् स्वीकुर्मः, वैट् हौस्, तत्र अध्यक्षः इति भवति। अनन्तरं तत्र उपाध्यक्षः, वैस् प्रेसिडेण्ट् इति भवति, क्याबिनेट् इति भवति। तस्य किं तद् कौन्सिलर्स् इति भवन्ति, अड्वैजर्स् इति भवन्ति, नेशनल् सेक्युरिटी कौन्सिल् इति भवति। तेषां सर्वेषां सम्बन्धः अध्यक्षेन सह भवति किल। सम्बन्धः भिन्नः तत्र। तथा वाक्ये अपि
क्रियापदमस्ति किल, क्रियापदेन सह अन्येषां पदानां सम्बन्धः भवति। तत्र सः सम्बन्धः एव कारकम् इति उच्यते। वाक्यं वाक्ये क्रियापदमेव मुख्यं, तेन क्रियापदेन सह अन्येषां पदानां सम्बन्धः वर्तते किल। उदाहरणं गृहमिति वदामि। गृहे एकरीत्या कः मुख्यः भवति, एकरीत्या माता एव मुख्या भवति किल। मात्रा सह अन्येषां जनानां सम्बन्धः वर्तते किल, न सम्बन्धः, सः सम्बन्धः एव कारकम् इति वाक्यविषये वदामि, व्याकरणविषये। अस्तु वा। क्रियापदेन सह अन्येषां पदानां सम्बन्धः यः भवति सः एव सम्बन्धः कारकम् इति उच्यते। अस्तु वा। सो तदनन्तरं वयं पठामः। इदानीं तत्र उदाहरणं, रामः प्रभाते उत्थाय, अथवा प्रभाते एव भवतु पर्याप्तं। रामः प्रभाते स्नानं कृत्वा मन्दिरं गच्छति इति वदामः। अस्तु वा। सो क्रियापदं किं? गच्छति। गच्छति। कः गच्छति? रामः। रामः गच्छति। प्रथमं कः करोति इति। क्रियापदं यदा भवति प्रथमं कः करोति, का करोति। तो भवत्यः तु उदाहरणं तत्र प्रथमं किमस्ति, कः का इत्येव मुख्यं तत्र भवति, न तु किं किम् अनन्तरं। तत्र भवत्यः तु सामान्यतया कुर्वन्ति एव। सामान्यतया गृहे भवत्यः किमपि पचन्ति, उदाहरणं मधुरं पक्त्वा तत्र स्थापयन्ति, अन्यत्र कुत्रचित् गच्छन्ति, आगमनात् परं पश्यन्ति एकं वा द्वयं वा तत्र मधुरं गतमस्ति। प्रथमं भवन्तः किं कुर्वन्ति, कः खादितवान् इति भवन्तः, अथवा कः स्वीकृतवान्, कः स्पृष्टवान् इति पृच्छन्ति किल। प्रथमं कः इति, हू हेस् डन् इट् इति। सर्वदा तदेव क्रियापदं स्वीकृत्य कः कृतवान् अथवा का कृतवती इति। गच्छति, कः गच्छति, रामः गच्छति। अनन्तरं भवति रामः कुत्र गच्छति। अत्र तु कुत्र इति प्रश्नः। सः खादति इति वदामः, किं खादति इति। तत्र तृतीयं पदं रामः मन्दिरं गच्छति इति अस्ति। सो एकरीत्या क्रियापदम् अनन्तरं कर्तृपदं तत्र योजयामः, तदेव प्रथमं कर्तृपदम्, अनन्तरं कर्मपदं योजयामः, कर्मपदं तत्र अस्ति चेत्। अस्तु वा। रामः मन्दिरं गच्छति इति। एकक्षणं, तत्र अत्र समयः 11 कैलिफोर्निया मध्ये। अहं किम् उक्तवान्, 10 to 11 इति उक्तवान् वा 10 to 11:30 इति उक्तवान् वा, किम् उक्तवान् अहं? 11:30 खलु महोदय। 11:30 वा 2:30 खलु, अहं चिन्तयामि 2:30 भवतां। अस्तु। तर्हि गच्छति, कः गच्छति, रामः गच्छति। रामः कुत्र गच्छति? 1 घण्टा पर्याप्तं। 1 घण्टा वा भगिनी? 11:00 एकवादनतः सार्धद्विवादनतः पर्यन्तं। सार्धद्विवादनमेव अत्र मम कृते अपि तदेव अस्ति। अस्तु, चिन्ता मास्तु। इदानीं भवत्याः वाट्साप् मध्ये तत्र चर्चां कुर्वन्तु, कृत्वा सूचयन्तु मां, तदनुगुणम् अग्रिमसप्ताहे कुर्मः। इदानीम् एतम् अंशं समाप्य वयं वर्गं समापयामः। अस्तु वा। गच्छति, कः गच्छति, रामः गच्छति। रामः कुत्र गच्छति? मन्दिरं गच्छति। रामः मन्दिरं गच्छति। रामः किं कृत्वा मन्दिरं गच्छति? उत्थित्वा, प्रभाते स्नानं कृत्वा। स्नानं कृत्वा। रामः कदा स्नानं कृत्वा मन्दिरं गच्छति? रामः प्रभाते स्नानं कृत्वा मन्दिरं गच्छति इति तथा भवति। अस्तु वा। इदानीं
गच्छति इति क्रियापदं तेन सह रामः प्रभाते अनन्तरं स्नानं कृत्वा एवं भिन्नानि पदानि तान् एकमेकं योजयन्तः भवामः तत्रैव सम्बन्धः अस्ति सः एव सम्बन्धः कारकमिति वदामः अस्तु वा इदानीं सो महोदय एकः प्रश्नः सो अन्वयस्य कारकस्य भेदः अस्ति वा अन्वयः इत्युक्ते भिन्नं कारकमिति भिन्नं परन्तु एकरीत्या तयोः अपि सम्बन्धः वर्तते सो कारकमनुसृत्य एव अन्वयः क्रियते तदेव अन्वयः इत्युक्ते किम् अन्वयः इति अस्ति किल तत्र एति इति क्रियापदम् अन्वेति अनु एति एति इत्युक्ते गच्छति अनुगच्छति इति अर्थः इत्युक्ते अन्यानि पदानि यत्र क्रियापदमस्ति क्रियापदम् अनुसरन्ति इति अर्थः तावदेव सो कारकम् इत्युक्ते तदेव कारकम् इत्युक्ते सम्बन्धः इति वदामः अन्वयः इत्युक्ते क्रियापदं प्रथमं गृह्णीमः तेन सह अन्यानि पदानि तत्र योजयन्तः भवामः इत्युक्ते अन्यानि पदानि क्रियापदम् अनुसरन्ति अनुगच्छन्ति इति अन्वयः अस्तु अन्वेति इति अन्वयः अन्वेति अनु एति अन्वेति इति अन्वयः अस्तु धन्यवादः महोदय सो तर्हि तत्र इदानीं क्रियापदं मुख्यमपि अवगतम् सो क्रियापदम् इत्युक्ते किं क्रियां सूचयति किल तत्र क्रियापदानि भवन्ति क्रियापदानां मूलं किं धातुः धातुः क्रियापदानां मूलं भवति धातुः सो धातुः इति भवति तदनन्तरं कश्चित् प्रत्ययः आगच्छति तेन क्रियापदं भवति इति चिन्तयामः अस्तु वा इदानीं तु भवन्तः यथा बालाः फार्मुला इति लिखन्ति किल तथा लिखितुमिच्छन्ति धातुः प्लस् कश्चित् प्रत्ययः एरो मार्क् कुर्वन्तु क्रियापदम् इति लिखन्तु अस्तु वा इदानीं क्रियापदानां मूलं धातुः इति न उक्तवन्तः सो धातुः इति वदामः कति धातवः सन्ति संस्कृत व्याकरणानुसारं 2200 न उपसर्गाः पादयः तद् भिन्नं तद् भिन्नं धातुः 2000 धातवः 2000 तत्र सन्ति संस्कृतभाषायाम् उदाहरणम् अहम् एवं करोमि किल अत्र एतन्निमित्तमपि कश्चित् धातुः अस्ति एतदपि वक्तुं शक्नुमः एवम् अहं स्वयं ताडयामि तन्निमित्तमपि कश्चित् धातुः अस्ति उदाहरणम् इत्युक्ते 2000 धातवः सन्ति यत्किमपि भवन्तः कुर्वन्तु तन्निमित्तं कश्चित् धातुः भवति इति अर्थः तत्र सो एवं तत्र 2000 धातवः एतेषां धातूनां विभजनं भवति विभजनं नाम क्लासिफिकेशन् भवति सो तत्र भिन्नप्रकारणे क्लासिफिकेशन् सन्ति एकं क्लासिफिकेशन् भवति तत्र तेषां रूपाणि कथं भवन्ति प्रथमं तु सत्यं भिन्नप्रकारेण वयं चिन्तयितुं शक्नुमः एते सर्वे धातवः 10 गणेषु विभक्ताः तत्र गणः इति वदामः गणः इत्युक्ते तत्र कश्चित् ग्रूप् इति ग्रूपिङ्ग् उदाहरणं भू इति कश्चित् धातुः भवन्तः जानन्ति भवति इति क्रियापदं भू इति धातुः भू इति यः धातुः अस्ति सः धातुः अन्ये तथा धातवः ते सर्वे प्रथमगणे सन्ति भ्वादिगणः इति वदामः भू आदिगणः भ्वादिगणः तत्र प्रथमगणः भ्वादि इत्युक्ते भू इति प्रथमम् अस्ति आदौ आदिः प्रथमः धातुः भू इति अनन्तरम् अन्ये अपि
भवन्ति भुवादयः इति वदामः। अस्तु वा? तथैव प्रथमगणः, द्वितीयगणः, तृतीयगणः, चतुर्थगणः, दशमगणः अस्ति। दशमः गणः यः अस्ति तत्र प्रथमं धातुः भवति चुर् इति। चोरयति, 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 चुरादिगणः इति वदामः। तथा सो प्रथमगणः एवं दशगणानामपि नामानि भवन्ति। तदपि भवन्तः तानि ते गणानां नामानि इति कानि इति भवत्यः जानीयुः। कृपया एकवारं तत्र क्रियापदकोष्ठकं नाम तत्र धातुकोशाः इति वदामः किल, तादृश धातुकोशाः सन्ति चेत् धातुरूपनन्दिनी इति संस्कृतभारत्याः हेग्डे महोदयेन रचितं पुस्तकम्, अथवा बृहद्धातुकुसुमाकरः इति अन्यत् पुस्तकम्, अथवा रूपचन्द्रिका इति अपरं पुस्तकम्। एतेषु पुस्तकेषु तत्र गणाः के इति सूच्यन्ते। अन्यत्रापि व्याकरणपुस्तकानि भवन्ति, तत्रापि भवन्ति एव। गणः इति गणशः दशसु गणेषु विभक्ताः सन्ति। तद् एकं विभजनं। द्वितीयं विभजनं भवति तत्र क्रियापदमस्ति, क्रियापदस्य रूपं कथं भवति तदनुगुणम्। उदाहरणं परस्मैपदी अथवा आत्मनेपदी इति वदामः। उदाहरणं गच्छति इति क्रियापदं, तत्र गम् इति धातुः, तस्य रूपं सर्वदा परस्मैपदी रूपमेव भवति। गच्छति, गच्छतः, गच्छन्ति, अथवा उत्तमपुरुषे गच्छामि, गच्छावः, गच्छामः इति भवति। सो तत्र परस्मैपदी इति वदामः, परस्मैपदी रूपम् इति वदामः। आत्मनेपदी इत्युक्ते किञ्चित् भिन्नं। तत्र वर्तते, वर्धते, राजते, शोभते, तथा वर्तते, वर्तेते, वर्तन्ते, वर्ते, वर्तावहे, वर्तामहे इति उत्तमपुरुषे। तत्र रूपाणि किञ्चित् भिन्नं भवति। तत्र आत्मनेपदी इति रूपम् इति वदामः। केचन धातवः सन्ति, यथा पच्, पचति इति अस्ति किल, तादृश तत्र पच् इति धातु, डुपचुषि इति वदामः। तत्र उभयपदी धातुः इत्युक्ते तद् परस्मैपदी रूपमपि स्वीकरोति, आत्मनेपदी रूपमपि स्वीकरोति। उभयपदी इति वदामः तत्र। सो तथा क्रू अपि तथैव। क्रू करोति इति क्रियापदं, करोति, कुरुते, द्वयमपि अस्ति, तथा भवति। सो एवम् आत्मनेपदी, परस्मैपदी, आत्मनेपदी अथवा उभयपदी इति वदामः। तथैव इतोपि एकं विभजनं भवति। सकर्मकः धातुः, अकर्मकः धातुः इति वदामः। सकर्मकः अकर्मकः इत्युक्ते किं? तत्र सकर्मकः इति अस्ति। इत्युक्ते कर्मपदं वाक्ये भवितुम् अर्हति, तदा सकर्मकः इति वदामः। उदाहरणं पठति, बालकः पठति। बालकः किं पठति? पुस्तकं पठति। पूर्णवाक्यं, बालकः पुस्तकं पठति। पठति, तत्र कर्मपदम् अस्ति पुस्तकमिति। पिबति, बालिका पिबति। बालिका किं पिबति? बालिका जलं पिबति। जलं पिबति। खादति, तत्र शिशुः खादति। शिशुः किं खादति? मधुरं खादति, मधुरं खादति। तत्र पुस्तकं, तत्र दुग्धम् अथवा किमपि उक्तवन्तः किल, तद् अथवा मधुरम्, एतत् सर्वं कर्मपदं तत्र भवति। कर्मपदम् अस्ति। तदर्थमेव पठ इति धातुः, पा पिबति इति धातुः, अनन्तरं खाद, खादति इति, खाद इति धातुः। एते सर्वे धातवः सकर्मकधातवः। तेषां क्रियापदानि यत्र भवन्ति तत्र कर्मपदं भवितुम् अर्हति इति अर्थः। अस्तु वा? सकर्मकधातुः इति वदामि। परन्तु अन्यानि क्रियापदानि सन्ति, तेषां धातवः। उदाहरणं हसति, बालकः हसति। बालकः किं हसति? उत्तरं नास्ति।
उत्तरं नास्ति। तदर्थमेव हसति, रोदिति, धावति। अश्वः धावति, अश्वः किं धावति? उत्तरं नास्ति। अथवा चलति, तत्र गुरुः चलति, गुरुः किं चलति? कार्यानं चलति। न न न न न चालयति, तद् भिन्नं, तद् भिन्नं। अश्वः चलति अश्वः वेगेन चलति। अश्वः एकक्षणम् वेगेन चलति। वेगेन कर्मपदं नास्ति खलु? एकक्षणं। कर्मपदं, कर्मपदं नाम किं? द्वितीया विभक्तौ भवेत् तत्र, तस्मिन् अर्थे, तस्मिन् वाक्ये। वेगेन इति तृतीया विभक्तिः, तत्र तु कथम् इति भवति, किम् इति न ज्वलति भवति। अपि अकर्मकः एव खलु? ज्वलति, ज्वालयति, ज्वलति। हा, दीपः ज्वलति, सत्यं। सो एतानि क्रियापदानि, एतेषां धातवः अकर्मकः इत्युक्ते यदा यस्मिन् वाक्ये एतेषां क्रियापदानि भवन्ति तेषु वाक्येषु कर्मपदं न भवितुम् अर्हति। तदर्थमेव अकर्मकः इति वदामः। तदेव सकर्मकः अकर्मकः। इदानीम् अहं भवतां कृते द्वयं ददामि। भवतां समीपे तदस्ति किल? 12 पेज् हैण्डौट् अहं प्रेषितवान्। प्रथमस्तरीय करपत्राणि। तत्र पेज् 5 and 6 गच्छन्तु। गत्वा प्रथम पंक्तिः अस्ति किल? पठति, गच्छति, क्रीडति, भवति अस्ति इति किमपि अस्ति किल? फस्ट् कालम्। पेज् द्वयमपि, पेज् 5 और पेज् 6 वेरी क्विक्ली रिव्यू कृत्वा कः अकर्मकः इति सूचयन्तु। यत्र अकर्मकः अस्ति तत्र X मार्क्, सकर्मकः अस्ति चेत् either tick mark अथवा you can just leave it like that blank। किमर्थमित्युक्ते अनेके धातवः सकर्मकाः, केचन धातवः अकर्मकाः सन्ति। अकर्मकः के इति भवन्तः कुर्वन्तु। भवतां कृते निमिषत्रयस्य क्विज़् इदानीम्। अहं योजयामि, भवन्तः एकैकः शीघ्रं वदन्तु, अस्तु वा? द्रष्टुं शक्नुवन्ति वा? आम्। अस्तु, तर्हि पठति। सो अहं यदा अहं वदामि तत्र अकर्मकः अस्ति चेत् भवन्तः झटिति वदन्तु, अस्तु वा? पठति, क्रीडति, क्रीडति इति तत्र अकर्मकः। भवन्तः प्रायः न जानन्ति, क्रीडिति धातुः अकर्मकः धातुः संस्कृतेन, अस्तु वा? भवति अकर्मकः, अकर्मकः, भू इति धातुः अकर्मकः। क्रीडति, भवति, अस्ति, त्रयमपि अकर्मकः वा? अनन्तरं सर्वं तत्र लिखति, खादति, मिलति इति अकर्मकः। मिलति, हसति। महोदय अत्र बालकः मित्रं मिलति आगच्छति खलु तदा? कं मिलति, मित्रं मिलति नास्ति वा? अशुद्धं। मिल इति धातुः अकर्मकः। केन सह मिलति इति वक्तव्यम्। ओ, केन सह? मित्रेण सह? केन सह? ओ, अस्तु, केन सह, अस्तु वा? सो तत्र इदानीं किं जातं? ट्रान्स्लेशन् फ्रम् आङ्ग्लभाषा तेलुगु भाषा। मित्रं मिलति वाक्यम् अशुद्धं वा महोदय? मित्रं मिलति वाक्यम् अशुद्धं वा? अशुद्धं। मित्रेण सह मिलति। प्राथमिकस्तरे यदा सम्भाषणं भवति, अहं भवत्या अत्र कोऽपि जनः अहं गृहम् आगच्छामि, अनन्तरं तत्र भवति वा अथवा कोऽपि वदति, ओ गोविन्दं मिलितवान्, अहं किमपि न वदामि सम्भाषणसमये, परन्तु व्याकरणानुसारम् अशुद्धं। गोविन्देन सह मिलितवान्, गोविन्देन सह मिलितवती इत्येव वक्तव्यम्, अस्तु वा? सो तत्र किं जातम्? अहम् इदानीं समयः नास्ति, तदर्थमेव अहं वदामि। तत्र
क्रीडति अकर्मकः भवति अकर्मकः भवति तत्र एतानि तु क्रियापदानि एतेषां धातवः अकर्मकाः भवन्ति अस्तु वा क्रीडति भवति अस्ति अनन्तरं मिलति हसति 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 अकर्मक अनन्तरं निन्दति सकर्मकः धावति अकर्म धावति अकर्म पत्नी निन्दति पत्नी पतिमेव निन्दति भगिनी पश्यतु भगिनी सो निन्दति इति सकर्मकः निन्दति अपि सकर्मक सः आगच्छति अकर्मक सकर्मकमेव परन्तु शुद्धवाक्यं कथं भवति ज्योति निन्दति ज्योति कं निन्दति ज्योति गोविन्दं निन्दति गोविन्दं निन्दति सम्यक् एव वा अन्य विकल्पः एव नास्ति तत्र रामः मित्रेण सह मिलति नास्ति भगिनि पुत्रं निन्दति अस्ति खलु अम्बा पुत्रं निन्दति तदा भवति खलु एकक्षणं भवति तत्र इदानीं तु गोविन्दस्य निन्दा भवति निन्दनं भवति भवति वदति न केवलं ज्योति परन्तु ज्योति पुत्रेण सह पुत्र्या सह भूत्वा इत्युक्ते त्रयः अपि गोविन्दं निन्दन्ति वन एक्स मास्तु 3x भवतु इति वा भवती वदति न महोदय गोविन्दः ज्योतिं निन्दति वा गोविन्देन सह ज्योतिं निन्दति वा तत्र तु कर्मपदं गोविन्दं निन्दति इति तथा गोविन्दम् अस्तु धन्यवादः अस्तु तर्हि तत्र इदानीं समयः नास्ति भवन्तः किं कुर्वन्तु गृहपाठरूपेण तत्र प्रथमकालं मध्ये यानि क्रियापदानि सन्ति तद् दृष्ट्वा तत्र वाक्यानि रचयन्तु किम् इति सामान्यतया तत्र भवति उदाहरणं गच्छति तत्र तु किञ्चित् भिन्नं तत्र तु किं न भवति कुत्र इति वक्तव्यं तत्र किम् अथवा कुत्र इति उक्त्वा सकर्मक एव खलु महोदय गम् धातु सकर्मः धातुः परन्तु अत्र प्रश्नवाचके कुत्र एव आगच्छति खलु एक्चुअली किमपि सम्यक् एव किं गच्छति तत्र किम् इत्युक्ते कुत्र इत्येव अर्थः भवति तत्रापि चिन्ता नास्ति सकर्मकमेव भगिनि सकर्मकमेव सकर्मकः उत्तिष्ठति एव अकर्मकः स्था धातुः खलु स्था इति धातुः अस्तु अग्रे सरामः सो इदानीं किं जातं सकर्मकः धातुः अकर्मकः धातुः इति ज्ञातवन्तः इदानीं कोऽपि धातुः भवतु सर्वेषां धातूनां कर्तरी प्रयोगे वाक्यं भवति एव इत्युक्ते उदाहरणं बालकः पठति सकर्मकः धातुः बालकः हसति अकर्मकः धातुः इत्युक्ते तत्र तु कर्मपदस्य आवश्यकता नास्ति कर्तरी प्रयोगे इत्युक्ते तत्र तन्नाम कर्तरी प्रयोगे सर्वेषां धातूनां वाक्यं भवति एव अस्तु वा कर्तरी प्रयोगे इदानीं कर्मणि प्रयोगः इत्युक्ते किं तद् इदानीं किञ्चित् तत् पठित्वा समापयामः निमिषचतुष्टये समापयामः तो कर्तरी प्रयोगः इत्युक्ते तत्र अंशत्रयं भवति लिखन्तु कर्तरी प्रयोगे लिखितवन्तः वा कर्तरी प्रयोगे इति लिखित्वा प्रथमांशः क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च अहम् एकरीत्या वदामि परन्तु भवन्तः यथा भवत्यः इच्छन्ति तथा लिखन्ति पुनः एकवारं वदतु किम् अनुसरति क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च पुरुषः इत्युक्ते किं वयम् उक्तवन्तः तत्र क्रियापद धातुः भवति धातूनां रूपाणि भवन्ति क्रियापदरूपाणि
तद् क्रियापदरूपाणि यथा वयं नामपदविषये उक्तवन्तः किल पञ्च अंशाः इति अन्तं लिङ्गं शब्दः विभक्तिः वचनमिति तथा क्रियापदविषये अपि भवति। तत्र किं भवति धातुः कः इति उदाहरणं गच्छति इति धातुः क्षम्यतां क्रियापदं तत्र गच्छति इति क्रियापदं तत्र किं वदामः गम् इति धातुः प्रथमं धातुः कः इति वदामः सः धातुः कीदृशः इति वदामः परस्मैपदी धातुः सकर्मकः इति वदामः अहम् उक्तवान् किल तत्र गणशः भवति गणं गणः कः इति कदाचित् न जानीमः सो चिन्ता नास्ति परन्तु परस्मैपदी अथवा आत्मनेपदी तद् ज्ञातव्यं किमर्थम् इत्युक्ते तदनुगुणमेव रूपाणि भवन्ति सकर्मकः अकर्मकः इति वक्तव्यं तदनुगुणं तत्र वयं प्रयोगविषये ज्ञातुं शक्नुमः तदर्थं तदवश्यकं धातुः कः गम् इति धातुः कीदृशः धातुः परस्मैपदी धातु परस्मैपदी वदामः नकारान्तः पुल्लिङ्गः परस्मैपदिन् शब्दः पदी पदिनौ पदिनः यथा स्वामी स्वामिनौ स्वामिनः वनमाली वनमालिनौ वनमालिनः नकारान्तः तत्र अस्तु वा पदी इति भवति परस्मैपदी काम सकर्मकः काम कीदृशः इति अभवत् अनन्तरं कः लकारः इति वदामः वर्तमानकालः तदर्थमेव लट् लकारः इति वदामः लट् लकारः प्रथमपुरुषः प्रथम सः गच्छति बालकः गच्छति तत्र तु प्रथमपुरुषः भवति प्रथमपुरुषः एकवचनं सो तत्र किं किम् अस्ति धातुः कीदृशः धातुः तत्र तु 2a 2b परस्मैपदी सकर्मकः तथा वदामः अनन्तरं किम् उक्तवान् लकारः कः कस्मिन् लकारे कः लकारः इति लट् लकारः कः पुरुषः किं वचनम् आहत्य 6 अंशाः भवन्ति परन्तु एकरीत्या 5 अंशाः एव कः धातुः कीदृशः धातुः अनन्तरं कः लकारः कः पुरुषः किं वचनम् अत्रापि 5 इतोपि एकः अंशः अस्ति परन्तु यदा धातुः इति वदामः तत्रैव वदामः यथा कीदृशः इति परस्मैपदी सकर्मकः 2a 2b इति उक्तवान् तथा धातुः अस्ति किल कः धातुः इति तत्रैव धातुः कस्मिन् अर्थे धातोः प्रयोगः इत्यपि भवति गम् गतौ इति तत्र वदामः यथा अमेरिकादेशे ट्रेसी कैलिफोर्निया एडिसन् न्यूजर्सी वयं केवलं नाम नगरस्य नाम न वदामः झटिति स्टेट् नाम अपि वदामः तथा धातुविषये अपि धातुः कस्मिन् अर्थे तस्य धातोः प्रयोगः भवति तदपि वदामः गम् वदामः गतौ गति क्रिया यदा भवति तत्र गम् धातुः तथा अस्तु वा अस्तु इदानीं समयः जातः अग्रे वयं पठामः तो तत्र कर्तृपदं समापयामः कर्तृपदं क्षम्यतां किम् उक्तवान् क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च इत्युक्ते प्रथमपुरुषः प्रथमपुरुषे भवति एकवचने अस्ति कर्तृपदं क्रियापदमपि एकवचने भवति बालकः पुस्तकं पठति पठति इति अस्ति बालकः इति प्रथमपुरुषः पठति इति प्रथमपुरुषः बालकः इति एकवचनं तदर्थं पठति इति एकवचनं द्वितीय अंशः तत्र कर्मपदं कर्तृपदं प्रथमा विभक्तो भवति कर्तृपदं प्रथमा विभक्तो भवति अस्तु वा कर्मपदं द्वितीया विभक्तो भवति कर्मपदम् अस्ति चेत् इत्युक्ते सकर्मकः धातुः कर्मपदं भवितुम् अर्हति तर्हि कर्मपदं द्वितीया विभक्तो भवति तद् अंशत्रयम् अस्तु वा सो इदानीम् अत्र विरमामः कर्तरीप्रयोगः कर्तरीवाक्यं नाम एवमेव तत्र कर्तृपदं कर्मपदं क्रियापदम् इति भवति इति चिन्तयामः तर्हि
कर्म क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च कर्तृपदं प्रथमा विभक्तौ भवति कर्मपदं द्वितीया विभक्तौ भवति एवम् अंशत्रयं कृपया एतत् सर्वं पठन्तु वयम् अग्रिमसप्ताहे मिलामः अत्र मङ्गलश्लोकं समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांतिः अत्र रेकार्डिंग स्थगयामि अनन्तरं कृपया सर्वे